So the Katha is as follows. The glories of Papankusa Ekadasi, which occurs during the waning moon in the month of September-October, are described in the Brahma Vahirat Purana in the conversation between Lord Krishna and Maharaj Yudhishthira. Maharaj Yudhishthira said, O Madhusudan, what is the name of the Ekadashi that occurs during the waxing moon in the month of September-October? Please be kind and explain this to me. Lord Krishna replied, O best of kings, the name of this Ekadashi is Papankusa Ekadasi. Now please hear the glories of this Ekadashi that destroys all one's sins. Some people also call this Ekadashi Papankusa Ekadasi. One should particularly worship Lord Padmanabh on the day of this Ekadashi. This Ekadashi awards a person heavenly pleasures, liberation, and his desired results. Just by chanting the holy names of Lord Vishnu, one can attain the piety of visiting all the holy places on the earth. If a conditioned soul, in spite of indulging in various sinful activities due to illusion, takes shelter and offers obeisances at the lotus feet of Lord Hari, who is expert in delivering the fallen souls, then such a person does not have to go to hell. Those Vaishnavas who criticize Lord Shiva and those Shaivites who criticize Lord Vishnu will both undoubtedly go to hell. The result one obtains by performing 1,000 horse sacrifices or by performing 100 Rajasuya sacrifices cannot be equal to 1/16th portion of the piety one obtains by following this Ekadashi. There's no piety in this world which is equal to the piety earned by observing this Ekadashi. Therefore, there is no other day as sanctified on this day of Ekadashi, which is very dear to Lord Padmanabh. O King, as soon as a person fails to observe Ekadashis, sins begin to reside in his body. This Ekadashi awards his followers heavenly pleasures, liberation, freedom from disease, beautiful women, wealth, and food grains. O maintainer of the earth, if one observes this Ekadashi and remains awake on that night, he easily goes to the abode of Lord Vishnu. Lord Krishna continued, O best of kings, by observing the vow of this Ekadashi, one can deliver 10 generations from his mother's family, 10 generations from his father's family, and 10 generations from his wife's family. If a person observes this Ekadashi either in his childhood, youth, or old age, he does not suffer the miseries of material existence. One who strictly observes this Papankusa or Papankusa Ekadashi is relieved of all sinful reactions and at the end of life returns to the abode of Lord Vishnu. If a person gives away gold, sesame seeds, land, cows, food grains, water, umbrellas, or shoes in charity, then such a person does not have to go to the abode of Yamraj. Anyone who spends his day without engaging in pious activities is like a dead man, although he is breathing. His breathing is compared to the bellows of a blacksmith. O best of kings, a person who digs wells and lakes for the benefit of others, who donates land and houses, and who performs other pious activities such as sacrifices, is not subjected to the punishment of Yamraj. It is a result of piety only that people live long lives, become rich, take birth in high-class families, and become free from disease. The purport is that the direct result of observing Ekadashi is to attain devotional service to Krishna, and the indirect result is to attain temporary material benefits. Papankusa Ekadashi ki jai. So, some very powerful benefits of performing this Ekadashi, and some pretty heavy stuff if one doesn't perform Ekadashi. So it's a good job to do Ekadashi as best as we can. For the benefits, really, is to please the Supreme Lord. In fast to become closer to the Supreme Lord. That's the main reason to fast. It's the day of Lord Hari. Try to remember him as much as possible. Try to do as much spiritual activity as possible. It's a very sweet day, actually. So, Radhika, anything you'd like to share? Sorry, I didn't realize I was on mute. That's okay. It's just so amazing. Ekadasis anyway are such an opportunity for us to
live that one little, not even the whole day, but just a few moments in the Lord. So thank you for reading that, Mataji. It's lovely. Mhm. No, thank you. Very good. So, Papankusa Ekadasi ki jai. And it's said, that we should remember Vishnu, so which is what we're going to do now. 1,000 names of Vishnu. So over to you, Radhika. Thank you. Do you want us to put it up? Yes, of course. Yes, if you have. Yeah. Yes, sister. Good. And are you explaining some of the verses as you're going along? Yes, I am. So last Ekadasi we did, I think, 3 verses. So wonderful. Okay. we're starting, so we can start again. Okay, good. Okay. Over Sahasranama is a stotra or a shlok which has 1,000 names of the Lord. Extremely powerful. In fact, somebody told me that in Vaishnava temples, including in ISKCON and the Hare Krishna temple in Bangalore, they intend to begin reading or listening to this more often because it's just so powerful. Wow, good. The Lord. Yeah. It's to help with good health. It's supposed to help with making us remember how important it is to be grateful for whatever we have. And just meditate on Lord Vishnu and his 4 forms, 4 hands. It's very even more powerful to listen to these names more than chant them. Wow. Let us start. Yes. Very good. शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेः पौर्तमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैष्णवाय उवाच श्रुत्वा धर्मान् शेषेण पावनानि सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कं कमर्चन्त प्राप्नुयुर्मर्णवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं च पन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवे रचेन्नरः सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं ने शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः
ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विशिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुस्तुप्तथा देवो भगवान् देवकीसुतः अमृतां शुत्वो बीजं शक्तिर्देवकीनन्दनः कृसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुस्तुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शुत्वो भानुरिति देवकी नन्दन सृष्टेति शक्तिः उद्भवः क्षोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकम् श्राङ्गधन्वागधाधरयत्रस्तं रथाङ्गपाणिरक्षोभयति नेत्रम् त्रिसामासामगसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकालेति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोधन्वत् प्रदेशे शुचिमनिविलसत्सैकते मुक्तिकानां माला क्लिप्तासनस्थस्फटिकमणिनिभै मुक्तिकैमण्डिताङ्गः शुभ्रैरप्रेरतप्रयुपरिविरचितै मुक्तपीयूषवर्षैः आनन्दीन पुनीयाधरिनलिलकथा शङ्खपाणिर्मुकुन्दः बहुपादौ यस्य नाभिर्व्यदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोध्यो मुखमपि दह्नो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीठकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं शकिरीतकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलस्थोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुधस्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाख्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णोर्वशत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतवृद्धात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञो शैर्येव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानो भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रथमः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राय शाश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्तिककुद्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजापवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिश्रुतः वसुर्वसुमनः सत्य समात्मा संमितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा भद्रोर्विश्वयोनिषुचिश्रवाः अमृत शाश्वत स्थानोर्वरारोहो महातपाः सर्वगः सर्वविद्वानोर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्तविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्धंशश्चतुर्भुजः
भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाजतः अनघो विजयोजेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघसुचिरूषितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपु श्रीमान् अमे आत्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचित्तमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभ प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्दाता सन्तिमान् स्थिरः अजो दुर्मशनः शास्ता विशुरात्मासुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुरारथीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संभ्रमर्थनः अह संवर्तको वह्निनलिलोधरनीधरः सुप्रसाद प्रसन्नात्मा विश्वदित् विश्वभुक् विभुः सत्कर्ता सत्कुतः साधु जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छिचिः सिद्धार्थ सिद्ध संकल्प सिद्धितः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्तनो वर्तमानश्च विविक्तश्रुतिसागरः सुभुजो धूर्तरो वाह्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजोद्युतिरः प्रकाशात्मा प्रतापनः बुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशो भास्करद्युतिः अमृतांशुत्पवो भानुशशबिन्दुः सुरेश्वरः औषधं जगजस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगाधिकृत्युदावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्ट शिष्ठेष्ठ शिखण्डी नरुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतित प्राण प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्र प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारनस्तार शूर शौर्यजनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महद्भिर्वृत्तो वृत्तात्मा महाक्षोकरध्वजः अतुलशरभो भीमः समयज्ञो भवेर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभनो देव श्रीकर्म परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो वहः व्यवसायो व्यवस्थान संस्थान स्थानतो ध्रुवः परति परमस्पष्ट सुष्ठ पुष्ट सुभीक्षणः रामो विरामो विरजो मार्गो नेयो नेयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणद प्रणवप्रतुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्दोक्षजः ऋतुर्सुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावनस्तानु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्रे क्षामः क्षामः समेहनः यज्ञयुजो महीजष्टु क्रतुः सत्रं सताङ्गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रदः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृद् मनोहरो जितक्रोधो वीरभाभुर्विधारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मभृद्धर्मकृत् धर्मी सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमिर्सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेषु देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृत्पोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोम पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो धाशारस्साद्वताम्पतिः जीवो विनियता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिररन्तात्मा महोधतिशयोऽन्तकः अजो महाधः स्वाधाव्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्माद्रिविक्रमः महर्षिर्कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्थितसाध्यक्ष महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी
गुह्यो कबीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजित कृष्णो धृतसङ्कर्षणोचितः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवानन्दी वनमाली हलायुतः आदित्यो ज्योतिरादित्य सहिष्णुर्गति सप्तमः सुदन्वाखण्ड परशुद्धारुणोद्रविनप्रदः दिवस्पृक् सर्वदिव्यासो वाचस्पतिरयो निजः त्रिसामासामगस्साम निर्वाणं भेषजं विशक् सन्न्यासकृच्छमश्चान्तो निष्ठा शान्तिपरायणम् शुभाङ्गश्शान्तिदश्रेष्ठा कुमुदकुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संसेक्षाक्षेमकृच्छिवः श्रीवत्सवक्ष श्रीवास श्रीपति श्रीमताम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिध श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वङ्गशतानन्दो नन्दे ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्न सर्वतिश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतितर प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीर शौरि शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामी कान्तकृतागमः अनेतेश वपुर्विष्णु वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रिय स्तोत्रं स्तुतिस्तोत्रारणप्रियः पूर्ण पूर्णयता पुण्य पुण्यकीर्तिर्नामयः मनोजवस्थितगरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सप्तरायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामनः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदोतुप्तो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एको नैकस्सवक्कं किं यत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चङ्गनाङ्गदी वीरः विषमशून्यो कृताशीरजलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोककृत् सुमेधा मेधजोधन्य सत्यमेधाधराधरः तेजो वृषोद्युदुरः सर्वषष्ठभुताम्बरः प्रगृहो निग्रहो व्यग्रो नैकशृङ्गो गताग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समवर्तो निवृत्तात्मा दुर्जयो दुरधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गुलोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसन शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभः सर्वभागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदकुण्डरकुण्डप्रजन्यपावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजिच्छत्रुतापनः न्यक्रोदोदुम्बरोस्वास्तच्चानूरान्धनिषूदनः सहस्राक्षी सप्तजिह्वः सप्तेदा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनुबृहत्तु शस्तूलो गुणपुण्युक्कुणो महान् अधृतस्वधृतस्वास्तु प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामतः आश्रमशमनः क्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितातमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विका सत्य सत्य धर्मपरायणः अभिप्राय प्रियाहूरः प्रीकृत्प्रीतिवर्धनः विहाय सगते ज्योतिः सुरचित्तभुविक्विभुः रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तहुत भुक्तोक्ता सुखतो नैकतोऽग्रजः अनिर्भिन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलव्ययः स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोधकुण्डली चक्री विक्रम योजित शासनः शब्दाधिक शब्दसः शिशिर शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः क्षमिनाम्बरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवन पर्यवस्थितः अनन्तरूपोऽनन्तः श्रीजितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः
अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वगः सत्कृताचार प्राणदप्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्ववितेकात्मा जन्म मृत्युचरार्दिकः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञे यज्ञभृत्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादि एव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकीनन्दन षष्ठा शिटीशपापनाशनः शङ्खबृन्नन्दकी चक्री श्राङ्गदन्वागधाधरः रथाङ्गपाणिरक्ष्योभः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमालिकदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽपि रक्षतु वनमालिकदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुवासुदेवोऽपि रक्षतु वनमालिकदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुवासुदेवोऽपि रक्षतु श्रीवासुदेवोऽपि रक्षतु ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशिक्षेण प्रकीर्तितं यैदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुद्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योधनसमुद्रस्य शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान्य सतोताय स्तुतिस्तकतमानसः सहस्रं वासुदेवस्य नाम्नामेकत्र कीर्तयेत् यश प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तोमुच्यते रोगात् बद्धोमुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येत आपन्न आपदः दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युचराव्याधि भयं नैवोपजायते इमं स्तवमधीयान श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखं शान्ति श्रीधति स्मृतिकीर्तिभिः न क्रोधो न मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसजन्धार्क नक्षत्राखं दिशो भूर्महोदतिः वासुदेवस्य वीर्येण वृदितानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसम् जगद्वशे वर्तते तं कृष्णे सचरराचरम् इन्द्रियाणि मनोबुद्धिर्सत्त्वं तेजोबलं द्युतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारप्रथमं परिकल्पते प्रभवो धर्मो धर्मस्य प्रपुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमां जङ्गमं जेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाश्राष्टानि विज्ञान एतत् सर्वं जनार्दनात् एको विष्णोर्महद्भूतं पृथक् भूताननेकवशः स्त्रीलोकान् व्यापभुक्तात्मा भुक्ते विश्वभुवव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पतेति चेत् पुरुष श्रेय प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् नमः इति श्री अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां भ्रात्रा भवजनार्दना श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयो ॐ नमः इति श्रीव्यास उवाच वासनात् वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पद्यते पण्डितै नित्यं श्रोतुमिच्छाम्यहं प्रभो श्रीश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे
Sahasranam Tastulyam Rama Nama Varanane. Shri Rama Nama Varananam Namayate. Brahmovacha Namostvavantaya Sahasramurtaye Sahasrapadaksha Shirorubahve Sahasranamne Purushaya Shashvate Sahasrakoti Yugadharine Namaha Sahasrakoti Yugadharine Nama Om Namayate Shri Sanjaya Uvacha Yatra Yogeshwara Krishno Yatra Patho Dhanudharaha Tatra Shri Vijayo Bhute Dhruva Nitirmatir Mama Shri Bhagavan Uvacha Ananyas Chintayanto Mam Ye Jana Pariyupasate Tesham Nityabhiyuktanam Yogakshemam Vahamyaham Paritrānāya Sadhūnām Vināṣāya Sadushkrutām Dharma Samsthapanādhārya Sambhavāmi Yuge Yuge Artha Vishannas Titilascha Bhita Ghoreshu Chapyashu Vartamānāh Samkirti Narayana Shabdamartam Vimukta Dukha Sukhino Bhavattu Kayena Vacha Manasendriyerva Buddhyatmana Va Prakriti Swabhavat Karomi Yat Sakalam Parasmai Narayanaiti Samarpayami Sarvam Shri Krishna Arpanamastu. Harihi Om. Hare Krishna. Thank you so much, Radhika. Very, very nice. So nice to hear you recite the Vishnu Sahasranam. Fantastic. Actually, I forgot to mention, we wanted to remember a couple of people whose health is not so good, or one has passed away, in fact. That person is Kamakshi's mother, and Shushila Ben. And yes, another person was Manoranjan. Was it in Mauritius or in Bharat, but going back to Mauritius. But also we want to remember Dipesh, who's Lina's nephew, so that he is going through operation soon. Hopefully can recover from that very quickly. So we want to dedicate the satsang to all these three. So yes, Radhika, go for the explanations of the verses. Yeah, sure. Could I share my screen? Oh, please? yeah, brilliant. Brilliant. Yeah, you can. Yes, very good. I'll stop share this side. Yeah. Okay. Okay, thank you. So only because we went through only 3 verses last week, I thought it will be good to start again from the top because there are more people today. And we're recording it, so it's good, yeah. So shall we do 3 or 7? Up to you, whatever you, if you're up for it, go for the 7. Up to you, whatever you. Yeah, okay. So the first bit, and Vishnu Sahasranam has not begun yet. So it's this part that you see on the screen, 1 to 36 is when it begins. So before that, we have a little meditation prayer and a dhyana shloka. Om Shuklam Bharadaram Vishnum Shashivaranam Chaturbhujam Prasannavadanam Dhyayet Sarva Vikna Upashantaye. Okay, would anybody like to try? Hare Krishna, can I try? Shuklam Varadhanam Vishnu Shashivaranam Chaturbhujam Prasannavadanam Dhyayante Sarva Vigna Shayante. Sorry, Satyam Satyai. Hare Krishna. Thank you. So this is the very first shloka, and many people would know this by heart because every time we begin some work or a new project or you go for an exam, my mom, my grandparents used to say Shuklam Bharadhanam, which basically means before you begin anything, you think of Lord Vishnu, you meditate upon him, and then you get going on that task. The meaning is one should meditate on Vishnu, Shuklam Bharadharam Vishnum, dressed in white robes, Shashivaranam Chaturbhujam, moon-colored, four-armed, with a cheerful face for the removal of all obstacles. So first, any project you have to begin, think of Lord Vishnu and say these 2 lines, and they're very auspicious. Moving on. I don't know this by heart, but I'll try reading this. Yes, Virada Vaktradhya
Parisadhyaha parasatam Vignam Nihnanti Satatam Vishwakshenam Tamashraye. Anybody would like to try? Second one. Yes, the second one. Yashadiradoksa Parishada Pasha Satam Vignam Nirvignante Sakama Vishwa Srenam Taman Shreya. Thank you, Mataji. The elephant-faced one. Now this we have gone to Ganesha. The elephant-faced one, along with his innumerable attendants, would always remove obstacles as we depend on Vishwakshena, as we depend on Vishnu. Vyasam Vasishtanaptaram Shaktir Portamakalmasham Parasharatmajam Vande Shukatatam Taponidhim. Vyasam Vasishtan Taram Shakti Proktam Labasham Parasharatvam Jvamvandeshu Shuktatam Tataponidhim. Thank you, Mataji. I salute Vyasa, the son of Vasishtha, the grandson of Shakti, the immaculate son of Parasara, the father of Shukata, the treasure of austerities. And why Vyasa? Because Vyasa is who brought us the story of Mahabharata, and it is through the battlefield of Kurukshetra that the Vishnu Sahasranam is believed to have been narrated by Bhishma Pitama. Vyasaya Vishnurupaya Vyasarupaya Vishnave Namo Vai Brahmanidhaye Vasishthaya Namo Namaha. Hare Krishna. Vyasaya Vishnu Rupaya Vyasarupaya Vishnave Namo Vaishnava Brahmanidaya Vasisthaya Namo Namah. Hare Krishna. Hare Krishna. O Vyasa in the form of Vishnu, O Vishnu in the form of Vyasa, O Vasishtha, the treasure of the Brahman, I offer my obeisances unto thee again and again. In the Bhagavad Gita, Krishna says that among sages, I am Vyasa. Vyasa is in the form of Vishnu and Vishnu in the form of Vyasa. O Vasishtha, the treasure of the Brahman, I offer my obeisances unto thee again and again. Avikaraya Shuddhaya Nityaya Paramatmane Sadaikarupa Rupaya Vishnave Prabha Vishnave Vishnave Sarvajishnave. Avikaraya Suddhaya Nityaya Paramatmane Sadeva Karupaya Vishnave Sarva Vishnave. Hare Krishna. Thank you, Mataji. Bow I before Vishnu, who is pure, who is not affected, who is permanent, who is the ultimate truth, he who wins over all the mortals in this world. Yasya smarana matrena janma samsara bandhanat vimuchyate namastasmai Vishnave Prabha Vishnave. Yasya Smarana Matrena Janma Samsara Bandhanat Vimuchyate Namastasya Vishnava Prabha Vishnave. Hare Krishna. Obeisances to that Vishnu, the all-powerful Vishnu, whose remembrance alone frees one from the bondage of birth and death. Om Namo Vishnave Prabha Vishnave Shri Vaishwampayana Uvacha Shrutva Dharmana Seshena Pavanani Sasharvashah Yudhishthira Shantanavam Punarevabhyabhashata. Om Namo Vishnave Prabha Vishnave Shri Vaishamyapya Yana Uvacha Sasrutva Dharma Seshena Pavanani Chasharvasha Yudhishthira Santana Om Puranare Vyapyam Bhashata. Hare Krishna. Hare Krishna. Thank you, Mataji. The meanings. Sri Vaishwampayana said, Sri Vaishwampayana said, having heard the dharma in its entirety and the holy ones in all respects, Yudhishthira again addressed Shantanu.
Okay, we can continue the meanings in the next round of Ekadasi, which is on the 21st, I think. Yes, Thank and that'll be part of the Damodar month, so very important Ekadasis. Oh, So thank you very much, and thank you, Dina, for wonderful darshan of Radha Krishna. Very beautiful. All Krishna's mercy, Prabhuji. Thank you, Radhika, for reciting it so beautifully as usual. Hare Really, Krishna, thank you, Mataji. really nice. Yeah. Anything you want to add, Radhika? Well, no, really, just pleased to be here and pleased to see so many, because last few Ekadasis, I think everybody was busy traveling in India. So nice to see old friends. So thank you Yeah. very much for the Yeah, opportunity. good to see you too. Mm. Thank you. Hare Appreciate Krishna, it. Hare Krishna, Prabhuji, Mataji. Hare Krishna. Krishna. Hare Hare Krishna, everybody. Krishna. Thank you. Thank you. Yeah. Bye. Hare Krishna. Hare Hare Krishna. Krishna.